अश्वः शोणगुणवाच्य शोणः वर्तते नाम रक्तवर्णीयः वर्तते सोऽपि धावति वेगेन धावति त्रिजनाः किं वदन्ति शोणो धावति इत्युक्ते शोणगुण शोणवर्णीयः अश्वः धावति इति तेषाम् आशयः भवति। अतः शोणपदस्य मुख्यार्थस्य परित्यागः अत्र न क्रियते। शोणपदस्य मुख्यार्थस्य अपरित्यागं कृत्वा मुख्यार्थं बोधयितुं कश्चित् अन्यः अर्थः मुख्यार्थेन सह योज्यते। अतः अत्र अजहत् लक्षणा अवगतम्? जहत् अजहत् लक्षणायां तत्त्वमसि इति तद् उदाहरणमस्ति। तत् सोऽयं देवदत्तः तत्त्वमसि इत्यादि उदाहरणं वर्तते। काकेभ्यो दधिरक्षताम् इत्यत्रापि तु जहद अजहद वेदांत परिभाषाकाराः तदेव वदन्ति काकेभ्यो दधिरक्षतां जहद अजहद लक्षणायाः उदाहरणं तु काकेभ्यो दधिरक्षताम् इति वर्तते। छत्रिणो यान्ति इत्यपि छत्रिणो यान्ति अजहद लक्षणः अजहद इत्युक्ते छत्रधारिणः पुरुषाः गच्छन्ति इत्यर्थः किल। तत्र जहद अजहद न भवति यतोहि तत्र जहद इत्युक्ते छत्रिणो यान्ति इत्यत्र कस्य मुख्यार्थस्य परित्यागः क्रियते? मुख्यार्थस्य परित्यागः न क्रियते। इत्युक्ते छत्रिणो यान्ति इति अर्थस्य परित्यागः न क्रियते, अपि तु छत्रधारिणः पुरुषाः यान्ति। तत्र वाक्यार्थे छत्रस्यापि अन्वयः भवत्येव। करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। इदानीम् उच्यते आनन्दमयो अभ्यासात् इति सूत्रमस्ति। अतः उच्यते इदं यद् अधिकरणम् अस्ति तत्र वस्तुतः कः विचारः वर्तते? एषः आनन्दमयः कः इति। तैत्तिरीयोपनिषदि तत्र अन्नमय प्राणमय मनोमय विज्ञानमय आनन्दमय इति पञ्चकोशाः निरूपिताः। तत्र अन्ते आनन्दमयः इति श्रूयते। तर्हि एषः आनन्दमयः कः इति निर्णेतुम् इदम् अधिकरणम् आरभ्यते। इदानीम् एतस्मिन् अधिकरणे वर्णकद्वयमस्ति। अतः आनन्दमयाधिकरणस्य द्विधा अर्थः सम्भवति। अतः इदानीम् इतः आरभ्य एतस्य अधिकरणस्य अन्तिमं यत् सूत्रमस्ति तावत्पर्यन्तम् एकं वर्णकमस्ति। ततः परम् एतेषां सर्वेषां सूत्राणां पुनः प्रकारान्तरेण व्याख्यानं भाष्यकारेण क्रियते। तद्वितीयं वर्णकं भवति नाम वर्णकान्तरं भवति। अतः तद्दृष्ट्या अस्माभिः एतद् पठनीयमस्ति। इदानीं किमस्ति? आरम्भे आनन्दमयः कः? तर्हि पूर्वपक्षी अत्र वदति कि आनन्दमयः जीवः। पूर्वपक्षी वदति आनन्दमयः जीव संसारी आनन्दमयः भवितुमर्हति। अनन्तरं सः युक्तिभिः प्रतिपादयति अपि आनन्दमयः जीवः अस्ति। सिद्धान्ती वदति आनन्दमयः जीवः नास्ति अपि तु परमात्मा इति। युक्तिभिः एतत् सर्वं साध्यते प्रथमे वर्णके। द्वितीयं वर्णकं यदा आगच्छति तदा वयं पुनः पश्यामः। इदानीम् अत्र आनन्दमयः इत्यत्र आनन्दः इति अस्ति। आनन्द अपि च मयट् इति प्रत्ययः वर्तते आनन्दमयः इत्यत्र। आनन्दमयः इति एकमेव पदमस्ति किन्तु तत्र मयट् प्रत्ययः वर्तते। आनन्दः इत्युक्ते ब्रह्मणः स्वरूपभूतः आनन्दः एव। अतः भाष्यकारः समामनन्ति तैत्तिरीयके नाम तैत्तिरीयोपनिषदि अन्नमयं प्राणमयं मनोमयं ज्ञानमयं चानुक्रम्य आम्नायते। तैत्तिरीयोपनिषदि एते पञ्च कोशाः अन्नमय इत्यादि संज्ञकाः पञ्चकोशाः तत्र निरूपिताः सन्ति। अतः कोशवत् आच्छादकत्वात् इमे कोशाः इति उच्यन्ते। यथा कोशः धनम् आच्छादयति। कोश इत्युक्ते वालेट् भवति किल। यथा धनम् आच्छादयति तन्मध्ये कियत् धनम् अस्ति तद् ज्ञातुं न शक्यते बहिष्टात् दृष्ट्वा। तद्वदेव
इमे ये कोशाः सन्ति ते कोशाः आत्मानम् आच्छादयन्ति। अतः एकैकस्यापि कोशस्य यद् आवरणं भित्त्वा अन्ते विद्यमानं यद् आत्मतत्त्वम् अस्ति तद् वस्तुतः ज्ञेयं साक्षात् कर्तव्यं वर्तते। अतः तद् आत्मतत्त्वम् अत्यन्तं सूक्ष्मं वर्तते, अपि च अत्यन्तं दुर्लभं ज्ञेयं भवति। अतः तद् निरूपयितुम् इमे पञ्चकोशाः तत्र उपस्थापिताः सन्ति। अनन्तरं तैत्तिरीये एवम् अस्ति न, अन्योन्यत्र आत्मा अन्नमयः, आत्मा अन्नमयः, ततः परमात्मा प्राणमयः, ततः परमात्मा मनोमयः, ततः परमात्मा विज्ञानमयः, अनन्तरम् अन्ते उच्यते एषः आत्मा आनन्दमयः। एवम् अतः पञ्चकोशाः तत्र आम्नाताः सन्ति। अन्ते एवं श्रूयते तैत्तिरीयके, तस्माद्वा एतस्माद् विज्ञानमयात् अन्योन्यत्र आत्मा आनन्दमयः एवं श्रूयते, है न। तद् यदि एकवारं समग्रं प्रकरणं द्रष्टव्यं भवति तर्हि इतोपि स्पष्टं भवति। तैत्तिरीयोपनिषदः द्वितीयवल्लो इदम् आगच्छति। आदौ द्वितीयवल्लो किमस्ति, आरम्भः कथमस्ति प्रकरणस्य, ब्रह्मविदाप्नोति परं, यः ब्रह्मविद् भवति सः परम् आप्नोति। अनन्तरं तद् ब्रह्म कीदृशं वर्तते, सत्यं ज्ञानम् अनन्तं ब्रह्म एवम् उक्तमस्ति। अनन्तरं तद् ब्रह्म वर्तते, तद् यो वेद निहितं गुहायां परमे व्योमं सः, गुहायां निहितं, परमे व्योमं गुहायां निहितम् एतादृशं ब्रह्म यो वेद यः जानाति सोऽश्नुते सर्वान् कामान्, सः सर्वान् कामान् अश्नुते प्राप्नोति, सः ब्रह्मणा विपश्चितेति। अनन्तरं तस्माद्वा एतस्माद् आत्मनः आकाशः सम्भूतः, तत्र पुनः सृष्टिः, आकाशाद् वायुः, वायुरग्निः, एवं रूपेण निरूप्य ततः परम् एवम् उच्यते पञ्चभूतानाम् उत्पत्ति, ततः परं प्रजानाम् उत्पत्तिः, प्रजानां संरक्षणार्थम् अन्नस्य उत्पत्ति। कस्मिन् अनुवाके अस्ति? द्वितीय अनुवाके, नाम द्वितीयवल्लौ आनन्द किमस्ति, प्रथमा शिक्षावल्ली वर्तते, द्वितीया ब्रह्मानन्दवल्ली, तृतीया भृगुवल्ली वर्तते, ब्रह्मानन्दवल्ल्यां द्वितीय, है न। अनन्तरं तदुच्यते अन्नं हि भूतानां ज्येष्ठम्, अन्नाद् भूतानि भवन्ति, जातानि अन्नेन वर्धन्ति, एवम् उक्त्वा अनन्तरम् अत्र उच्यते तस्माद्वा एतस्माद् अन्नरसमयात् अन्योन्यत्र आत्मा प्राणमयः, पुनः तत्र आत्मा प्राणमयः। तृतीय अनुवाके पुनः एतत् सर्वम् उक्त्वा अन्योन्यत्र आत्मा मनोमयः एवम् उच्यते। चतुर्थे अनुवाके आरम्भे यतो वाचो निवर्तन्ते एवं सर्वं निरूप्य ततः परं मध्ये एवम् उच्यते तस्माद्वा एतस्मात् मनोमयात् अन्योन्यत्र आत्मा विज्ञानमयः तेनेष पूर्णः। एतत् निरूप्य पंचमे अनुवाके विज्ञानं यज्ञं तनुते कर्माणि तनुते च एवं रूपेण आरम्भं कृत्वा ततः परम् उच्यते तस्माद्वा एतस्माद् विज्ञानमयात् अन्योन्यत्र आत्मा आनन्दमयः, है न। एतदेव विषयवाक्यम् इदानीम् अत्र भाष्यकारेण गृहीतमस्ति। एवं रूपेण क्रमः आगतः अस्ति। अतः पञ्चकोशाः तत्र निरूपिताः सन्ति। तत्र संशयः, है न, किम् इह आनन्दमय शब्देन परमेव ब्रह्म उच्यते यत् प्रकृतं सत्यं ज्ञानम् अनन्तं ब्रह्म इति। किम् अत्र आनन्दमय शब्देन परं ब्रह्म उच्यते, कीदृशं परं ब्रह्म, यत् प्रकृतं नाम एतस्यां वल्याम् आरम्भे एव यद् ब्रह्म प्रकृतं वर्तते, ब्रह्मविदाप्नोति परं सत्यं ज्ञानम् अनन्तं ब्रह्म, यद् ब्रह्म प्रकृतं वर्तते तदेव ब्रह्म एतस्मिन् प्रकरणे अत्र आनन्दमय शब्देन उच्यते, अथवा आनन्दमय शब्देन किञ्चित् अन्यदेव अत्र उच्यते इति संशयः अस्ति। किं वा अन्नमयादिवत् ब्रह्मणः अर्थान्तरम् इति, अथवा ब्रह्मणः अर्थान्तरम्, अत्र आनन्दमय शब्देन ब्रह्म न उच्यते, ब्रह्मणः अर्थान्तरं किमपि अन्यत् उच्यते। अत्र कथम् अर्थान्तरं तदुच्यते अन्नमयादिवत्। अन्नमयादिवत् इत्युक्ते अन्नमयः आत्मा इति आरम्भे उक्तं, किन्तु आत्मा अन्नमयः नास्ति, तद् भिन्नः आत्मा वर्तते। अतः
प्राणमयः आत्मा, तदपि नास्ति। अनन्तरम् उच्यते न तदपि आत्मा नास्ति, मनोमय आत्मा तदपि आत्मा नास्ति, ततः परम् उक्तं विज्ञानमय आत्मा, तदानीम् उच्यते विज्ञानमय अपि आत्मा नास्ति, अनन्तरम् आनन्दमयः आत्मा इति उक्तम्। इदानीम् आनन्दमयात् परः कश्चित् आत्मा अस्ति इति तत्र किमपि वाक्यं नास्ति। अतः एषः आनन्दमयः कः? किं यस्य ब्रह्मणः प्रकरणम् अस्ति तदेव ब्रह्म अत्र आनन्दमय शब्देन उच्यते अथवा किमपि अन्यत् उच्यते, है न? इदानीं प्रश्नः अत्र संशयः किमर्थम्? संशयस्य कारणं किम्? ब्रह्मणः प्रकरणम् अस्ति, तर्हि ब्रह्मैव आनन्दमय शब्देन उच्यते, संशयः कुतः? आत्मा ब्रह्मशब्दस्य अन्येपि अर्थाः भवन्ति, किन्तु अत्र ब्रह्मणि आनन्दमय शब्दस्य विचारः अस्ति किल, संशयः कुतः? आनन्दमय सम्बन्धी अर्थ आत्मनि अपि भवितुं शक्यते। न, जीवः अपि आनन्दमयः भवति किल, जीवः आनन्दम् अनुभवति वा न भवति? भवति। जीवः अस्ति उत ब्रह्म इति। अतः जीवात्मा अपि आनन्दमयः भवितुम् अर्हति किल। अतः अत्र आनन्दमय शब्देन जीवात्मा ग्राह्यः उत परमात्मा इति संशयः। किं तावत् प्राप्तं? तदा पूर्वपक्षी वदति ब्रह्मणः अर्थान्तरम्, ब्रह्मणः अर्थान्तरम्, आनन्दमय शब्देन ब्रह्म न ग्राह्यम्, अपि ब्रह्मणः अर्थान्तरम्, अमुख्यः एव, अमुख्यः आत्मा, अमुख्य आत्मा इत्युक्ते, मुख्य आत्मा इत्युक्ते परमात्मा, अमुख्य आत्मा इत्युक्ते जीवात्मा। अत्र अमुख्य आत्मा आनन्दमयः स्यात् इति पूर्वपक्षी वदति। कस्मात्? तदानीं सः वदति अन्नमयादि अमुख्य आत्मप्रवाहपतितत्वात्। एतत् सम्यक् अवगच्छन्तु। अन्नमयादि अमुख्यात्मप्रवाहपतितत्वात्, है न? पश्यन्तु, इदानीं सर्वत्र आत्मशब्दः वर्तते, है न? एतस्य प्रकरणस्य आरम्भतः एव आत्मा वर्तते। एषः आत्मा कीदृशः वर्तते? तदा आरम्भे किम् उक्तम्? अन्नमयः। एषः आत्मा अन्नमयः वर्तते। ततः परं मनोमयः, प्राणमयः, ततः परं मनोमयः, विज्ञान, ततः परं विज्ञानमयः, ततः परं आनन्दमयः। एवम् इदानीम् अन्नमयः मुख्यः आत्मा अस्ति वा अमुख्य आत्मा? अन्नमयः कः? अन्नमयः कः अस्ति? परमात्मा। अन्नमयः जीवः, जीवात्मा अस्ति वा परमात्मा? जीवात्मा, जीवात्मा अस्ति किल। जीवात्मा कृते एव अमुख्यात्मा इत्यपि शब्दस्य प्रयोगः अत्र आगतः। अन्नमय तो शरीर भवति न? अन्नमय तो शरीर भवति। शरीरम् अन्नमयः, मय इत्युक्ते इदानीम् अत्र अन्नेन संवर्धितं यत् शरीरम् अस्ति तत् शरीरविशिष्टः कः? जीवः। तत् शरीरविशिष्टः जीवः, अतः अन्नमयः जीवः। एवम् अन्नमय इत्यनेन शब्देन केन लक्षणया स्वीक्रियते अत्र जीवः? जीवः लक्षणा अत्रापि पुनः नाम अन्नमयः इत्युक्ते अथवा अन्न संवर्धित शरीरोपाधिकः जीवः अजः लक्षणः। उपाधि उपाधि, अतः किञ्चित् इतोपि अर्थान्तरं स्वीक्रियते, अजः लक्षणः। अतः अन्नमयः कः आत्मा वर्तते? जीवात्मा। इदानीम् एषः कश्चित् प्रवाहः वर्तते, अन्नमय, प्राणमय। प्राणमयः अपि कः अस्ति? जीवः। मनोमयः अपि कः? परमात्मा नास्ति, परमात्मनि मनः नास्ति। अतः अन्नमयः जीवः, प्राणमयः जीवः, मनोमयः अपि जीवात्मा अस्ति, विज्ञानमयः अपि जीवात्मा अस्ति। तर्हि तस्मिन्नेव प्रवाहे आनन्दमयः अपि पठितः, अतः आनन्दमयः अपि जीवात्मा एव स्यात् इति पूर्वपक्षिणां प्रथमा युक्तिः वर्तते, है न? अन्नमयादि, है न? अन्नमयादि प्रवाहपतितत्वात् इति प्रथमा युक्तिः वर्तते। यतोहि तत्र पञ्च कोशानां कश्चित् प्रवाहः वर्तते, स च जीवस्य विषये वर्तते। अतः तस्मिन्नेव प्रवाहे यत् पतितं भवति तदस्ति किल, एषः मीमांसादर्शने सन्दंशन्यायः इति उच्यते। सन्दंशन्यायः, है न?
व्याकरणेपि अस्ति किल किमपि तन्मध्ये पतितः तद्ग्रहणेन गृह्यते किमस्ति तन्मध्ये पतितानां वर्णानाम् आदिरन्तेन सहिता तत्र अस्ति किल प्रत्याहारनिर्माणे अस्ति किल तद्वदेव मीमांसादर्शने सन्दर्शन्याय इत्युक्ते किमपि कर्मद्वयमस्ति तर्हि कर्मद्वय मध्ये पतितं किमपि तृतीयं यद् कर्म भवति तत् कर्मपि कर्मद्वय सदृशमेव परिगण्यते तत् तृतीय मध्ये पतितं यत् कर्म भवति तत् पृथक् कर्म नास्ति इत्युक्ते कश्चित् एवं यागं करोति इदानीं तत्र काचित् क्रिया वर्तते अथवा किमपि विशिष्टं कर्म आगच्छति तत् कर्म करोति चिन्तयतु ज्योतिष्ठोम यागः अस्ति तत्र मध्ये किमपि कर्म करोति तर्हि क्रियाद्वयम् अस्ति तन्मध्ये क्रियाद्वयमध्ये पुनः किमपि नूतनं कर्म आगच्छति तर्हि नूतनं कर्म अपि ज्योतिष्ठोम कर्माङ्गम् एव ज्योतिष्ठोम कर्मणः अङ्गमेव इत्येव परिगण्यते इति तन्मध्ये पतितमस्ति सन्दंशन्याय अतः अत्रापि कश्चित् प्रवाहः वर्तते अन्नमयादि कोशानां तत्सर्वमपि अन्नमयादारभ्य विज्ञानमयपर्यन्तम् एते सर्वेपि जीवात्मसम्बन्धिनः सन्ति तर्हि अन्ते यदुक्तम् अस्ति तदपि आत्मसम्बन्धी एव स्यात् इत्युक्ते आनन्दमयः अपि जीव एव स्यात् यथा अन्नमयः जीवः तद्वदेव अन्नमय जीव प्राणमय जीव मनोमय जीवः तर्हि आनन्दमयः अपि जीव एव इति एषा युक्तिः यद्यपि भाष्यकारेण एतस्य युक्तेः खण्डनमग्रे क्रियते किन्तु इदानीम् अस्माभिः कथं चिन्तनीयं पूर्वपक्षिरूपेण चिन्तनीयं युक्तिः अवगता अग्रे अथापि स्यात् सर्वान्तरत्वात् आनन्दमयो मुख्यः एव आत्मा इति मध्ये सिद्धान्ती वदति किं न अत्र एतावत्पर्यन्तं यदस्ति तत्तु जीवात्मा वर्तते यतोहि अन्नमयः आत्मा इति पूर्वमुक्तं ततः परं तस्य खण्डनं कृतमस्ति केन प्राणमयः आत्मा अन्योन्यतर आत्मा अन्नमयात् सः प्राणमयः आत्मा इति उक्तमस्ति इत्युक्ते प्राणमयः आत्मा इति वाक्येन एतस्य खण्डनं जातम् अतः एतत् पूर्ववाक्यस्य खण्डनात्मकं परवाक्यं विद्यते अतः अत्र तु अन्नमयः परमात्मा नास्ति प्राणमयः अपि परमात्मा नास्ति मनोमयः अपि नास्ति विज्ञानमयः अपि नास्ति किन्तु आनन्दमयात् परम् एतस्य खण्डनात्मकं किमपि वाक्यं नोपलभ्यते इति मध्ये सिद्धान्ती वदति किमर्थं सर्वान्तरत्वात् इत्युक्ते आनन्दमयः सर्वान्ते उक्तः वर्तते आनन्दमयः इति शब्दः सर्वान्ते उक्तः वर्तते अतः इदानीं पठतु पुनः स्वस्तिका कथं सर्वान्तरत्वात् अथापि स्यात् सर्वान्तरत्वात् आनन्दमयः मुख्यः आत्मा इति मध्ये सिद्धान्ती वदति तदानीम् उच्यते पूर्वपक्षिणा न स्यात् मुख्यः आत्मा आनन्दमयः न स्यात् किमर्थं प्रियादि अवयवयोगात् चारिरत्वश्रवणात् न स्यात् प्रियाद्यवयोगाचारिरत्वश्रवणात् न स्यात् इत्युक्ते आनन्दमयः परमात्मा न स्यात् कुतः प्रियादि अवयवयोगात् शारीरत्वश्रवणात् च युक्तिद्वयम् इतोपि पूर्वपक्षी वदति प्रियादि अवयवयोगात् प्रियादि अवयवयोगात् अनन्तरं किमस्ति शारीरत्वश्रवणात् इदानीम् एतत् किमस्ति प्रियादि अवयवयोगात् एतत् किमस्ति तर्हि पुनः आरम्भे वयम् आगच्छामः एषः यः अन्नमयः वर्तते एतस्य सर्वस्यापि अन्नमयस्य प्राणमयस्य सर्वस्यापि अवयवकथनम् अत्र कृतमस्ति अवयवकथनं यथा चिन्तयतु अस्माकं शरीरं भवति अथवा अत्र एवं करोतु कश्चित् पक्षी स्वीक्रियताम् कश्चित् पक्षी भवति सः आकाशे डयते
इदानीं पक्षिणः कृते आकाशे डयनार्थं किं किम् अपेक्षते? पंखा। पक्षद्वयम् अपेक्षते। इतोपि न तस्य अवयवः के अवयवः आवश्यकाः? कश्चित् पक्षी वर्तते, तस्य पक्षद्वयं नास्ति, एवमस्ति, डयनं कर्तुं शक्नोति? किं के अवयवः अपेक्षिताः डयनार्थं? पक्षद्वयम्, इतोपि शिरः अग्रे, इतोपि तद् शिरसि सर्वम् आगतम्, आक् नाक् कान् सब आ गया न। पादौ अपि किञ्चित् चलित्वा एव उड्डयनं करोति। तदपि न, इतोपि एकमस्ति पुच्छं। जितने भी उड़ने वाले पक्षी जुड़ने हैं, पुच्छम तद भवति एव। ये चार, और ये चार जिसमें जॉइंट होते हैं, वो बीच का बॉडी, मध्य भाग सब चाहिए। एवं इदानीं तैत्तिरीयोपनिषदि किमस्ति, पुनः अत्र आगच्छामः। अन्नमयः वर्तते, एतस्य अन्नमयस्य एते अवयवाः के सन्ति, है न? तदत्र उच्यते, पश्यतु कि स वा एष पुरुषः अन्नरसमयः, प्रथमे अनुवाके अन्ते उच्यते। अनन्तरं मध्ये तस्य इदमेव शिरः, इदम् अन्नमेव तस्य शिरः वर्तते। अयं दक्षिणः पक्षः, अयम् उत्तरः पक्षः, अयम् आत्मा, इदं पुच्छं प्रतिष्ठा। एवमेव प्राणमयः इत्यस्यापि अङ्गानि उच्यन्ते। कथं? स वा एष पुरुषविदः एव, तस्य पुरुषविदताम्। अनन्तरं तस्य प्राणः एव शिरः, प्राणमयस्य प्राण एव शिरः। व्यानः दक्षिणः पक्षः, अपानः उत्तरः पक्षः, आकाश आत्मा, आत्मा मध्यशरीर, पृथ्वी पुच्छम्, एवं रूपेण। अनन्तरं मनोमय वर्तते, तदानीं तत्र उच्यते तस्य यजुरेव शिरः, यजुः शिरः, ऋग् दक्षिणः पक्षः, साम उत्तरः पक्षः, आदेश आत्मा, अथर्वांगी रसः पुच्छं प्रतिष्ठा। एवं एकैकस्यापि कोशस्य इमानि अङ्गानि युक्तानि वर्तन्ते। अनन्तरं चतुर्थः कः वर्तते? विज्ञानमय वर्तते। तदानीम् उच्यते तस्य श्रद्धेव शिरः, श्रद्धा शिरः वर्तते। ऋतं दक्षिणः पक्षः, सत्यम् उत्तरः पक्षः, योग आत्मा, मह पुच्छं प्रतिष्ठा। अनन्तरम् आनन्दमय इत्यस्यापि इदानीम् अत्र मुख्यम् एतदस्ति, आनन्दमयस्यापि प्रियादि अवयव योगा नाम आनन्दमयस्य अवयवाः सन्ति। आनन्दमयस्य अवयवाः सन्ति इत्युक्ते आनन्दमयः सावयवः वर्तते। के अवयवाः सन्ति? इदानीम् अत्र आगच्छन्तु, है न? तर्हि अन्योन्यतरात्मा आनन्दमयः, तेनेष पूर्णः, स वा एष पुरुषविद एव, तस्य पुरुषविदताम्, अन्वयं पुरुषविदः, तस्य प्रियमेव शिरः, प्रियादि अवयव, अतः तस्य प्रियमेव शिरः। मोदो दक्षिणः पक्षः, प्रमोदः उत्तरः पक्षः, आनन्द आत्मा, ब्रह्म पुच्छं प्रतिष्ठा। इदानीं पश्यतु, इदानीं पूर्वपक्षी वदति कि अत्र यदि आनन्दमय शब्देन मुख्यः आत्मा इत्युक्ते परमात्मा गृह्यते, तर्हि तु अत्र तु आनन्दमयस्य प्रियादि अवयवयोगः उक्तः वर्तते कि तस्य एषः शिरः वर्तते, एषः उत्तरः पक्षः, एषः दक्षिणः पक्षः, एषः आत्मा, इदं पुच्छं प्रतिष्ठा वर्तते। तर्हि परमात्मा तु निर्वयवं वर्तते, सावयवं कथं? सावयवं तु जीवात्मा अस्ति। अतः प्रियाद्यवयवयोगात् आनन्दमयः जीवः इति पूर्वपक्षी वदति। अवगतम्? अनन्तरं परमात्मनि न वक्तुं शक्यते। परमात्मनि अवयवाः न सन्ति किल? निष्कलं। तत्तु निष्कलमस्ति। निरञ्जनमस्ति किल? निरञ्जनमस्ति, निष्कलं। कला इत्युक्ते अंशाः न सन्ति, अतः न भवितुमर्हति। इतोपि तृतीया युक्ति पूर्वपक्षिणां का वर्तते? शारीरत्वश्रवणात्। शरीरस्य भावः शारीरत्वं, शरीरस्य भावः शारीरत्वं नाम किं? शारीरत्वं नाम सुख दुःख संस्पर्शः। सुख दुःख संस्पर्शः नाम यः सुखी भवति अपि च दुःखी भवति, है न? एतत् सर्वं शारीरत्वधर्माः सन्ति एते। इदानीम् एषः य आनन्दमयः वर्तते, एषः कदाचित् सुखी अपि भवति, कदाचित् दुःखी अपि भवति इत्यपि अत्र उक्तमस्ति।
इदानीम् आनन्दमयशब्देन परमात्मा गृह्यते, तर्हि परमात्मा तु आनन्दैकरसः वर्तते, स कदापि दुःखी न भवति। किन्तु अत्र तु आनन्दमयः कदाचित् दुःखी अपि भवति, नाम दुःखस्यापि आनन्दमयेन सह संस्पर्शः वर्तते इति उच्यते। तर्हि एषः आनन्दमयः कः स्यात्? जीवः। जीवः कदाचित् सुखी भवति, कदाचित् दुःखी भवति कर्मानुसारेण इति पूर्वपक्षिणां तृतीया युक्तिः। तृतीया है ना। इदानीम् अत्र पश्यामः, पुनः एकवारं वदामि, पश्यतु। इह तु तस्य प्रियमेव शिरः इत्यादि श्रूयते। प्रियादि अवयवयोगात् नाम तस्य प्रियमेव शिरः, मोदो दक्षिणः पक्षः, प्रमोद उत्तरपक्षः, एवं श्रूयते। शारीरत्वं च श्रूयते, है ना। शारीरत्वमपि श्रूयते। कस्य? आनन्दमयस्य शारीरत्वमपि श्रूयते। कथं शारीरत्वं श्रूयते? तदुच्यते तस्येष एव शारीर आत्मा, तस्य एष एव शारीरः आत्मा। शारीरः नाम एषः जीवः वर्तते, सः आत्मा। यः पूर्वस्य, इदानीं किम् अस्ति अत्र, इतोपि एका कल्पना वर्तते। एषः यः प्राणमयः वर्तते, तर्हि प्राणमयस्य शरीरं किम् अस्ति? प्राणमयस्य शरीरम् एषः पूर्वः कः? अन्नमयः। अन्नमयः प्राणमयस्य शरीरम् अस्ति। मनोमयः प्राणमयस्य शरीरम् नहीं, मनोमयस्य एषः प्राणमय शरीरम् अस्ति। विज्ञानमयस्य एषः मनोमयः शरीरम् अस्ति। अतः आनन्दमयस्य शरीरं किम् अस्ति? आनन्दमयस्य शरीरम् एषः विज्ञानमयः अस्ति, तस्येष पूर्वस्य। अतः एष आनन्दमयः अस्ति, एतेन पूर्वं किम् अस्ति? विज्ञानमयः। अतः एषः विज्ञानमयः एतस्य आनन्दमयस्य शरीरम् अस्ति, एतस्य शरीरम् अस्ति। अतः यस्य कोशस्य पूर्वे यद् भवति तत् तस्य शरीरम् अस्ति। अतः उच्यते तस्य एष एव शारीरः, एष नाम एष विज्ञानमयः एव शारीरः आत्मा वर्तते, यः विज्ञानमयः पूर्वस्य इति। न इत्युक्ते तस्य कः अर्थः? भाष्यकारः सम्यक् वदन्ति स्वयमेव कि तस्य पूर्वस्य कस्य? विज्ञानमयस्य एष एव शारीरः आत्मा, यः एषः आनन्दमयः इत्यर्थः, है ना। एवम् इत्युक्ते एषः यः आनन्दमयः अस्ति, सः आनन्दमयः सशरीरी वर्तते, एतस्य किमपि शरीरमपि अस्ति इति अर्थः अस्ति, है ना। इदानीं यदि शरीरमस्ति, एतेन किम् आगतम्? एतेन किम् आगतं? तदुच्यते सावयवम् आगतम्, अपि च सुख दुःख संस्पर्शः आगतः भवति। कथं? तदुत्तर भाष्यकारः वदन्ति न च सशरीरस्य सतः, है ना। सतः नाम षष्ठी एकवचनम् अत्र। सतः नाम तस्य सतः पुरुषस्य नाम चेतनस्य पुरुषस्य, कीदृशस्य? सशरीरस्य, शरीरसहितस्य सतः नाम सतः पुरुषस्य प्रियाप्रिय संस्पर्शो वारयितुं शक्यः। नाम यदि शरीरं भवति तदानीं प्रियः इत्युक्ते सुखम्, अप्रियः नाम दुःखम्। प्रिय अप्रिय संस्पर्शः वारयितुं न शक्यः। नाम शरीरं भवति तदानीं सुखं वा दुःखं भवत्येव। इदानीं यदि आनन्दमयः परमात्मा अस्ति इति स्वीक्रियते, तर्हि आनन्दमयस्यापि शरीरम् अस्ति, तर्हि आनन्दमयस्यापि सुख दुःख संस्पर्शः भवत्येव इति कथञ्चिदपि वारयितुं न शक्यते। तर्हि कः अर्थः आयाति? परमात्मापि सुख दुःखी, कदाचित् परमात्मा सुखी कदाचित् दुःखी इति अर्थः आगच्छति इति पूर्वपक्षी वदति न। अवगतम्? तस्मात् है ना। इदानीम् अतः त्रिभिः युक्तिभिः पूर्वपक्षी एषः आनन्दमयः मुख्यः आत्मा न भवितुम् अर्हति, न परमात्मा न भवितुम् अर्हति। तस्मात् संसारी एव आनन्दमयः आत्मा, संसारी नाम जीवः एव एषः आनन्दमयः आत्मा इत्येवं प्राप्त इदम् उच्यते इति रूपेण यदा पूर्वपक्षः प्राप्यते तदानीं भाष्यकारेण इदम् उच्यते। तदा सूत्रकारः वदन्ति आनन्दमयोऽभ्यासात्, आनन्दमयः अभ्यासात्, आनन्दमयः परमात्मा एव भवितुम् अर्हति इति सूत्रस्य अर्थः। कुतः? अभ्यासात्। तत्र अभ्यासः वर्तते, इत्युक्ते अभ्यासो नाम पुनः पुनः आवृत्ति अभ्यासः।
इत्युक्ते आनन्दशब्दस्य वेदान्तेषु परमात्मनि एव अभ्यासः दृश्यते। प्रयोगः पुनः पुनः प्रयोगः, अभ्यासः, आवृत्तिः दृश्यते परमात्मनि एव। जीवस्य कृते आनन्दशब्दस्य प्रयोगः कदाचित् कुत्रचित् अस्ति, किन्तु अभ्यासः नास्ति। परमात्मनः कृते आनन्दशब्दस्य बहुकृत्वः प्रयोगः दृश्यते, पुनः पुनः प्रयोगः दृश्यते। अतः एतेन हेतुना एषः आनन्दमयः परमात्मा भवितुम् अर्हति इति मुख्यः सिद्धान्तः वर्तते। इदानीं पूर्वपक्षिणा याः युक्तयः अत्र प्रोक्ताः सन्ति, एकैकस्यापि खण्डनमपि कर्तव्यं। मुख्यः सिद्धान्तस्तु उक्तः, किन्तु यावत्पर्यन्तं पूर्वपक्षोत्थापित युक्तीनां खण्डनं न क्रियते, निराकरणं न क्रियते, तावत्पर्यन्तं मुख्यस्य सिद्धान्तस्य स्थापनं न भवति। अतः तदिदानीं क्रियते। आदौ सूत्रार्थः उच्यते, पर एव आत्मा आनन्दमयो भवितुम् अर्हति। कुतः? अभ्यासात्। अभ्यासात् नाम परस्मिन्नेव हि आत्मनि, परस्मिन्नात्मना परमात्मनि आनंद शब्दो बहुकृत्वः अभ्यस्यते, पुनः पुनः तस्य अभ्यासः भवति। कथं? तदानीमत्र कतिपय श्रुतिवाक्यानि सन्ति कि आनन्दमयं प्रस्तुत्य कथम् उच्यते, रसौ वै सः, कुत्रचित् एषः आनन्दः रसशब्देन उक्तः वर्तते, अतः रसौ वै सः इति तस्यैव नाम तस्यैव परमात्मनः रसत्वम् उक्त्वा उच्यते। कथं? रसं ह्येवायं लब्ध्वा, रसं हि एव अयं नाम अयं जीवः अपि रसं लब्ध्वा आनन्दी भवति इति। अनन्तरं उच्यते आनन्द को ह्येव अन्यात् प्राण्यात् यदेष आकाश आनन्दो न स्यात्, एवं। अतः को ह्येव अन्यात् नाम यदि एषः आकाशः आनन्दो न स्यात्, नाम एषः आकाशः, आकाश इत्युक्ते अत्र पूर्णः आनन्दः, एषः पूर्णः आनन्दः आकाशः, यः साक्षी प्रेरकः वर्तते, यदि सः न स्यात्, को वा अन्यात् नाम चलेत्, चलनक्रियां कुर्यात् इत्युक्ते यदि परमात्मा न स्यात् तर्हि को वा चलनक्रियां कुर्यात्। अनन्तरं कः प्राण्यात्, को वा विशिष्य प्राण्यात् नाम जीवेत् इत्युक्ते न जीवेत्, एवम्। अनन्तरं यदेष एष ह्येव आनन्दयाति, एष हि एव आनन्दयाति, आनन्दयाति इत्यस्य अर्थः आनन्दयति इत्युक्ते एषः परमात्मा एव अन्यानपि आनन्दयुक्तं करोति, आनन्दयति। आनन्दयाति इति छान्दसः प्रयोगः, आनन्दयति इति भवति। अनन्तरम् अत्रैव तैत्तिरीये सैषानन्दस्य मीमांसा भवति। अत्र आनन्दवल्यां, ब्रह्मानन्दवल्यां पुनः शतगुणः आनन्दः इति कृत्वा ब्रह्मानन्दपर्यन्तनिरूपणं प्राप्यते। युवा स्यात् साधु युवा अध्यायकः स एकः मनुष्याणाम् आनन्द इति रूपेण तत्र आरम्भः भवति। अनन्तरं तस्य शतगुणः आनन्दः यक्षस्य, तस्य शतगुणः गन्धर्वस्य, देवगन्धर्वाणाम्, इन्द्रस्य, बृहस्पतेः, प्रजापतेः, एवं कृत्वा शतगुणः आनन्दः कृत्वा अन्ते किमुच्यते तत्र कि सैषानन्दस्य मीमांसा भवति। अनन्तरम् इयम् उपनिषद् वदति एतम् आनन्दमयम् आत्मानम् उपसङ्क्रामति, एतम् आनन्दमयम् आत्मानमपि उपसङ्क्रामति, कस्यापि उपसङ्क्रमणं कृत्वा यदा आनन्दं ब्रह्मणो विद्वान्, ब्रह्मणः आनन्दं विद्वान्, ब्रह्मणः आनन्दं ज्ञात्वा न बिभेति कुतश्चन भयं न प्राप्नोति इति। एवं आनन्दो ब्रह्मेति व्यजानात्, तैत्तिरीये पुनः भृगुविल्यामपि ब्रह्म आनन्दः ब्रह्मेव अस्ति इति व्यजानात्, विज्ञातवान् सः भृगुः इति च। श्रुत्यन्तरे च बृहदारण्यके अपि विज्ञानम् आनन्दं ब्रह्म, तत्रापि आनन्दशब्दस्य प्रयोगः ब्रह्मणि वर्तते इति, ब्रह्मण्येव आनन्दशब्दो दृष्टः। एवम् आनन्दशब्दस्य बहुकृत्वः ब्रह्मणि अभ्यासात् आनन्दमयः आत्मा ब्रह्म इति गम्यते इति मुख्यः सिद्धान्तः वर्तते। इतः परम्
यद् पूर्वपक्षिणा युक्तित्रयं प्रतिपादितं तस्य युक्तित्रयस्यापि निराकरणम् अस्ति। अग्रिमकक्षायां श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ।